हरि ओम्। अद्य वङ्गदेशस्य प्रसिद्ध उपस्कराः पञ्चफोरन् इति निर्माणं जायमानम् अस्ति। पश्यन्तु अत्र के पदार्थाः उपयुज्यन्ते। अत्र अस्ति कृष्णजीरक इत्युक्ते कलोञ्जी, शतपुष्प इत्युक्ते सौफ्, अनन्तरं मेथिका इत्युक्ते मेथिदाना, सर्षपबीजानि इत्युक्ते राई, अनन्तरं जीरकः प्रसिद्धः जीरा इति नाम्ना प्रसिद्धः अस्ति। एतेषां समप्रमाणेन स्वीकृत्य अहम् उपस्कराणां भर्जनं करोमि। भर्जनानन्तरं किञ्चित् काल बहु सम्यक् यावत्पर्यन्तं बहु सम्यक् परिमलः आगच्छति उपस्कराणाम्। अनन्तरं तस्य पिधानम् अनिलचुल्याः पिधानं करोमि। अनन्तरं तेषां चूर्णं भवति। एषः वङ्गदेशस्य प्रसिद्धः पञ्चफोरन्। भवन्तः अपि आस्वादयन्तु।